या घंटावरं भक्त्या देवदहावानलाञ्छनं तिरे घंटानादं कृत्वा समागतं प्रतिङ्ग्रो यदाम् ॐ शिव शिव शम्भो राज्ञेय प्रवर्तमानस्य हाद्यब्रह्मणः द्वितीयपरार्धे श्वेतवरः कल्पे वैवस्वतामन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे वरदकल्ले वरदवर्षे मेरोदग्नदिग्भागे श्रीशैलस्य पश्चिमप्रदेशे कर्नाटकदेशे बेङ्गळूरु महानगरे नन्दिनी बडावणे वीके रामण्ण रावणे नामधेयः एवं गुणविशेषण अस्यां नाना गोत्रभोस्यः नाना राष्ट्रोजातस्यः नाना नामधेयस्यः कन्नड शाश्वत साम्राज्य संघटने नामधेयस्यः पदाधिकारी नामधेयस्यः कार्यकर्ता नामधेयस्यः सह कुटुम्बानां समस्त बन्धुजनवर्गस्यः क्षेमः स्थैर्यः धैर्यः वीर्यः विजयः अभयः आयुः आरोग्य सकल भाग्य संपदाभिः वृद्ध्यर्थं महादैश्वर्य सकलैश्वर्य भोगैश्वर्य अष्टैश्वर्य सिद्ध्यर्थं धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं नव नवजनित संचित सोडित सकलहागामिकादिभौतिक आर्दैविकाध्यात्मिक त्रिविधा तापत्रय निवारणार्थं धनकनकादिवस्तुवाहनादिविरुद्ध्यर्थं मम आयुरारोग्यभागसिद्ध्यर्थं किलाण्डकोटिब्रह्माण्डनायक सुरगणवन्दित श्री